से अंदर आ रहा है, रिकॉर्डिंग कर लेता हूँ। जलम आनीतुम गच्छन्ति इति सर्वे जलम आनीष्यति कुतो गच्छन्ति भवत्य कुतो गच्छन्ति नाम हस्यं करोति कुतोजं पञ्चीकृतं अस्तु चित्रं करोतु आमां चलतु भवान् आगच्छामि चलतु तत्र तत्र अस्ति अस्तु चलतु चलतु भवत्या नाम किं धन्यवासिं महोदय अस्ति मम पितुः एषः अस्तु नमो नमः कुशलम अस्ति वा दरियाव सिंह ने था मेजा में बढ़िया बढ़िया मुंह मेजा में अब रुबा शब्द सीख गया अभी हाँ मुंह मजा में नहीं खेल रहा मुंह भी मजा में पते पते बस एक फोटो हाँ ले स्पष्टम पश्चात हूँ मैं पश्चात हाँ स्पष्टम् अस्पष्टम् अस्ति अस्तु भवत्याः गृहे कति जनाः सन्ति मम गृहे सप्त जनाः अस्ति सप्तजनाः सप्तजनाः अस्तु एषा मम भवती मातुलानी अस्ति अस्तु नमो नमः एषा मम भगिनी अस्ति भगिनी अस्तु एषा भगिनीस्य पुत्री अस्ति अस्तु एवं सा भवत्याः पितुः अस्ति अस्तु अस्तु हले हलो जलं पीतुं शक्नोमि न पिबतु कुण जलं जलं पिबतु पिबतु अस्तु खुद खुद हम जानामि के चलम चलम न जलम हां जलम अस्तु पिबतु अस्तु कुतः इतः रामतः अनेतु अस्तु एषः चषका अस्ति अस्तु अस्मिन् ग्रामे शान्त अस्ति युद्धं न करोमि न किमपि युद्धं कुत्र अस्ति अहं न दृष्टवान् नास्ति शान्ति अस्ति आमामां सर्वे जनाः शिक्षकाः अस्ति न तर्हि शान्ति अस्ति आमामां कति शिक्षकाः सन्ति मम ग्रामस्य मम ग्रामस्य चत्वारिंशत् अस्तु चत्वारिंशत् एण्ड् भवत्याः ग्रामे कति जनाः सन्ति कति जनाः पूर्णं पूर्वं सहस्रं तु गन्ति हा सप्तः सप्तः अस्तु सप्ततिः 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 जनाः अस्ति अस्तु अहं श्रुतवान् इति भवत्याः ग्रामे त्रिनिशतम् एकसहस्रं जनाः सन्ति अस्ति अस्ति सत्यं सत्यम् अस्ति तथा अस्तु अहं चलामि भ्रमणार्थं मिलामि आं चित्रं लेखनं हां करोतु अस्तु पुनः मिलामि हां बदलाव ले आए
मत चलाओ ना टाइम चलो Nama.